वागर्थाविव सम्पृक्तो वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पुनः संस्कृत प्रचाररतानां परम पूज्यानां गुरुकल्पानां धन्यवादं सविज्ञाय, हार्देन धन्यवादं सविज्ञाय। एवंच भवतां समेषां स्वागतं सविज्ञाय। ये अत्र समुपस्थिताः सन्ति, ये पश्यन्ति शृण्वन्ति, तेषां समेषां स्वागतं व्याहरामि। अद्य पुनः अहं भवतां सम्मुखे समुपस्थितोऽस्मि वैयाकरणसिद्धान्तकौमुद्याः अध्यापनार्थं। तत्र अधुना वर्णसमाम्नायोपरि विचारः प्रचलति। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इति मङ्गलाचरणोपरि विचारः सञ्जातः वर्तते। अथ संज्ञाप्रकरणमित्यत्र इति पङ्क्तेः अपि विचारः सञ्जातः। अधुना च अयुण् इत्यादि वर्णसमाम्नायोपरि विचारः प्रचलति। तत्र सन्देहः आसीत्, अत्र आयु इत्यादि वर्णेषु सन्धिः कथं न भवति, स्वादित्पत्तिः कथं न भवति, अर्थबोधकत्वं तु अस्त्येव, तस्मात् स्वादित्पत्तिः कथं न भवति, वर्णात्कारः इत्यनेन कारप्रत्ययः कथं न भवति, समासः कथं न भवति इत्यादयः आशङ्काः सन्त्येव। तेषां समेषां शङ्कानां निराकरणं करणीयम् इति धिया तत्र विचारः प्रचलति। तत्र अयुण् इत्यादि सूत्रेषु संधि आयु इत्यादिषु संधि कथं न भवति इति चेत् मया उक्तं संहितायाः अविवक्षणात् सौत्रत्वाद् वा संधि कार्यं न चेत् वदामि। अधुना पाठ चल रहा, पाठः प्रचलति, अर्ध बस अर्ध हो रहा। हाँ, आगच्छामि शीघ्रमेव। तर्हि किमस्ति, तत्र कार्याणि सन्ति बहवः, मध्ये मध्ये विघ्नम् उत्पादयन्ति, यतो हि श्रेयांसि बहु विघ्नानि इति तु मया पूर्वमेव उक्तं। यदि अच्छा कोई कार्य करिए तो उसमें बहुत सारे विघ्न आते, तो विघ्नम् उत्पादयन्ति। तथा च किमस्ति पश्यन्तु, अयुण् इत्यादि वर्णेषु तत्र किं न भवति, स्वादित्पत्तिः कथं न भवति इति चेत् संधिः कथं न भवति, समासः कथं न भवति, कारप्रत्ययश्च कथं न भवति इत्यादयः प्रश्नाः अत्र आगच्छन्ति चेत् तत् तेषां समेषाम् उपरि विचारः करणीयः चेत् तत्र संधिः कथं न भवति इति विषये मया उक्तं। तत्र किमस्ति, संहितायाः अविवक्षणात् तत्र संधिः न भवति। संहिता की हम क्या कर देते हैं, अविवक्षा कर देते हैं, जिसके कारण क्या नहीं होती है, संधि नहीं होती। क्यों? क्योंकि सभी संधि विधायक जो सूत्र हैं प्राय सभी में क्या है, संहिता का अधिकार है, जिसके कारण क्या होता है, संहिता की यदि अविवक्षा हो गई तो संधि कार्य नहीं हुआ। कहा भैया संहिता की अविवक्षा आप कहाँ कर सकते हो, सभी जगह कैसे आप संहिता की अविवक्षा कर सकते हो? तो कहा कि भैया संहिता विवक्षाधीन है वाक्य में। ये अयुण इत्यादि कैसे वाक्य हैं ये भी बता चुके हैं। ये तत्रितः एक पद समास धातु उपसर्ग तत्रितः भिन्नत्वं वर्तते वा, तस्मात् तत्र वाक्यत्वम् अस्त्येव, अतः वाक्यं वर्तते
तथा च अत्र संहितायाः विवक्षा कर्तुं शक्यते, तस्मात् विवक्षाधीना वर्तते, तस्मात् संहितायाः विवक्षणात् तत्र किं न भवति, सन्धिकार्यं न भवति इति उक्तं वर्तते। अपि च तत्र किं न भवति, स्वादित्पत्तिः न भवति, अनुकरणत्वेन सौत्रत्वाच्च वर्णेभ्यः न विभक्त्युत्पत्तिः अनुकरणं स्वीक्रियते। तत्र एतद् विषयेपि प्रतिपादितं विषये अनुकरणविषये तत्र पक्षद्वयं, भेदपक्षः अभेदपक्षः। भेदपक्षे अर्थवत्वं यदि भवति तर्हि तत्र वक्तव्यं सौत्रत्वाद् वर्णेभ्यो न विभक्त्युत्पत्तिः, अभेदपक्षे च अर्थवत्वमेव न भवति यतः न भवति विभक्त्युत्पत्तिः इति एतत् सर्वोऽपि विचारः सञ्जातः वर्तते। ततः च अत्र सन्धिः कथं न भवति इत्येतद् विषये एव मया गतदिने उक्तं। तत्र उपजीव्य विरोधात् सन्धिः न इति केचन वदन्ति। तेषां किं तात्पर्यम्, उपजीव्य विरोधात् इत्यस्मिन् उपरि एव विचारः प्रचलति। तत्र उपजीव्य विरोधात् सन्धिः न इत्यस्य तात्पर्यं किं चेद् वदामि भो, उपजीव्य विरोधात् इत्यस्य कारणविरोधः इत्यर्थः। तथा च यथा लोकव्यवहारे दृश्यते किमस्ति, पितुरुत्पन्नः पुत्रः पितरं न हन्ति, अर्थात जैसे पिता से उत्पन्न पुत्र अपने पिता को नहीं मारता है, उसी तरह से अर्थात अपने कारण के विघात में निमित्त नहीं बनता, कारण से विघाते निमित्तं न भवति, विघातं प्रति निमित्तः न भवति। तस्मादत्र तथैव अत्र पश्यन्तु किमस्ति, अच प्रत्याहार सिद्धि काले आद्गुण इत्यादीनाम् अनिष्पत्त्या तद अप्रवृत्तौ अविकृत अकारादिषु गृहीताचपद शक्तिः पश्चात् अच प्रत्याहारे ज्ञाते उपेन्द्र इव अत्रापि तत्प्रवृत्तौ तद्विरुद्धेत नहि सन्धिकार्ये कृते अविकृत रूप श्रवणं भवति इति उक्तं। तस्य किं तात्पर्यम् इति वदामि। तत्र किमस्ति पश्यन्तु, मया उक्तं कि घटित बुद्धौ घटकज्ञानं कारणम्, अर्थात वाक्यार्थज्ञाने पदार्थज्ञानं कारणं भवति। तथा च किमस्ति, वाक्यार्थज्ञाने आद्गुणः इत्यस्य वाक्यार्थज्ञाने तद घटक अच पदार्थज्ञानम् आवश्यकम्। यदि कश्चित् वदति आद्गुणः इत्यत्र घटकतया अच पदमेव न प्रविष्टं वर्तते, आद्गुणः इत्यत्र आद्गुणः इति वर्तते, अच नास्ति, तर्हि तत्र वक्तव्यं भो किमस्ति, सूत्रेष्वेव हि तत्सर्वं यद्वृत्तौ यच्चवार्तिके तत्र अच पदम् इको यणचित्यतः अच पदं तत्र गच्छति, अतः किं करणीयम्, अच पदं तत्र वर्तते, अतः च सूत्रे एव वर्तते, यतोहि सूत्रेष्वेव हि तत्सर्वं यद्वृत्तौ यच्चवार्तिके। तस्मात् अच पदार्थम् आद्गुणः इत्यत्र यावत् पर्यन्तम् अच पदार्थ ज्ञानं न भविष्यति तावत् पर्यन्तं किं न भविष्यति, तावत् पर्यन्तम् आद्गुणः इत्यस्य वाक्यार्थबोधः न भविष्यति। अतः आद्गुणः इत्यस्य वाक्यार्थबोधं प्रति तदघटक अचादि पदार्थ ज्ञानम् आवश्यकं वर्तते, अतः अच पदार्थ ज्ञानम् आवश्यकम्। तर्हि अच पदार्थस्य ज्ञानाय किं करणीयं, कुत्र गन्तव्यं, हलन्त्यं वर्णसमाम्नाय गन्तव्यं। तत्रैव किं करोति, अत्र ज्ञातव्यम् आद्गुण अयुण् इत्यादि वर्णानाम् आदिनन्तेन सहेता इत्यनेन सह एकवाक्यता भवति। एकवाक्यतया किं भवति, प्रत्याहारनिष्ठ शक्तिं बोधयति, प्रत्याहारनिष्ठां शक्तिं बोधयति। कः, अयुण् इत्यादि सूत्रं किं करोति, प्रत्याहारनिष्ठ शक्तिं बोधयति आदिनन्तेन सहेता इत्यनेन सह एकवाक्यतया। तर्हि किं भवति, शक्तिज्ञापकत्वं, शक्तिबोधकत्वं, शक्तिग्राहकत्वं कुत्र वर्तते, अयुण् इत्यादि सूत्रेषु वर्तते। तस्मात् अयुण् इत्यादि सूत्रं किमस्ति, शक्तिग्राहकत्वेन विधिसूत्रं वर्तते, शक्तिग्राहकत्वेन संज्ञासूत्रं वर्तते, विधिसूत्रमपि वर्तते अस्मिन् विषये अग्रे वदिष्यामि। तर्हि शक्तिग्राहकत्वेन किमस्ति, संज्ञासूत्रत्वमपि अत्र सिद्ध्यति। तस्मात् किं भवति, अच प्रत्याहार सिद्धि काले किं नास्ति, अतः अच पदार्थस्य ज्ञानम् आवश्यकम्। तत्र अच पदार्थ सिद्धि काले किं नास्ति, अच पदार्थ ज्ञान काले किं नास्ति, आद्गुण इत्यस्य सिद्धि अस्ति वा,
सिद्धि इत्युक्ते सफल वाक्यार्थ बोध जनकत्वम अस्ति वा नास्ति। सफल वाक्यार्थ बोध जनकत्वम तत्र नास्ति। यतो हि अच पदार्थस्य ज्ञानमेव नास्ति। तस्मात् आद् गुणः इत्यस्य अच प्रत्याहार सिद्धि काले सफल वाक्यार्थ बोधकत्वम नास्ति, सफल वाक्यार्थ बोध जनकत्वम वा नास्ति। अतः अच पदार्थस्य किं भवति, अच प्रत्याहार पदनिष्ठ यत् शक्ति ज्ञानं भवति तस्मिन् काले आद् गुणः किं न पर आद् गुणः इत्यस्य वाक्यार्थ बोधः न भवति। अतः आद् गुणः इति सूत्रेण किं न भवति, अयुण् इत्यादि सूत्रेषु आद् गुणः इति शास्त्रस्य प्रवृत्तिः न भवति। आद् गुणः इति सूत्रेण गुणकार्यं न भवति। तर्हि किं भवति, आ इ उ इत्यादि अविकृत रूपं भवति। किं भवति, अविकृत रूपं भवति। यदि गुण भवति चेत् कथं भवति, विकृत रूपं भविष्यति। गुण न भवति चेत् कथं भवति, आयु इत्यादि अविकृत रूपं भवति। अच प्रत्याहार सिद्धि काले कीदृशं रूपं वर्तते, विकृत रूपं वर्तते, अविकृत रूपं वर्तते वा, अविकृत रूपं वर्तते। यतो हि अच प्रत्याहार सिद्धि काले आद् गुणः इत्यस्य प्रवृत्तिः न वर्तते। तस्मात् अविकृत आद् गुणः इत्यनेन गुण न भवति। अतः कथं का स्थिति वर्तते तस्मिन् समये, अविकृत रूपा स्थितिः वर्तते, अविकृत रूप स्थितिः वर्तते, अविकृत अवस्था वर्तते। तस्मात् अविकृत अवस्थायामेव किं भवति, अच पदार्थस्य ज्ञानं भवति, अच प्रत्याहारस्य सिद्धिः भवति, अच पदनिष्ठ शक्तिग्रहः भवति। तदनन्तरं यदा अच प्रत्याहारस्य ज्ञानं भवति, सिद्धिः भवति, कुत्र, अविकृत अकारादिषु अच पदस्य ज्ञानं जातमस्ति इति इदम् अवश्यमेव ज्ञातव्यं, बोधव्यं। यत् किं भवति, अविकृत अकारादिषु किमस्ति, अच प्रत्याहारस्य अच पदनिष्ठ अच पदस्य शक्तिग्रहः संजातः वर्तते। अविकृत अकारादि जो हैं उन्हीं में क्या हुआ, अच पद का शक्तिग्रह हुआ। अब क्या होगा, यदि अब अच प्रत्याहार का जब ज्ञान हो गया तो आद् गुणः इस सूत्र का वाक्यार्थ बोध हो जाएगा। आद् गुणः जब इस सूत्र का वाक्यार्थ बोध हो जाएगा तो अब वो लगेगा। तो अब अगर वो यहाँ पर लग जाए, आयु इत्यादि में लग जाए तो क्या होगा, आई को गुण कर देगा तो क्या होने लगेगा, विकृत रूप हो जाएगा कि नहीं हो जाएगा, अविकृत रूप रह जाएगा, नहीं रह जाएगा। जिससे क्या होगी, उपजीव्य विरोध हो जाएगा, कारण विरोध हो जाएगा। क्यों, अविकृत रूप हो में शक्तिग्रह हुआ था और अविकृत रूप आज पदार्थ में शक्तिग्रह होने के बाद क्या हुआ, आज पदार्थ का शक्तिग्रह, आज प्रत्याहार निष्ठ शक्ति का ज्ञान हुआ। तदनंतर क्या हुआ, आद् गुणा का वाक्यार्थ बोध हुआ। अब उसका वाक्यार्थ बोध हो जाने के बाद यदि आद् गुणः उपेन्द्रः की तरह, जैसे उपधन इंद्रः उपेन्द्रः इत्यत्र यथा तस्य सूत्रस्य प्रवृत्तिः भवति, तद्वत् यदि अत्रापि अस्य सूत्रस्य प्रवृत्तिः भविष्यति चेत् किं भविष्यति, उपजीव्य विरोधः भविष्यति। यतो हि संधि कार्ये कृते अविकृत रूप श्रवणं भवति वा न भवति, तस्मात् किं भविष्यति, उपजीव्य विरोधः भविष्यति। अतः उपजीव्य विरोधात् संधिर्न इति केचन वदन्ति। तर्हि अत्र भट्टनागेशः वदति, भो उपजीव्य विरोधः नास्ति, अत्र किं नास्ति, उपजीव्य विरोधः नास्ति। कथं नास्ति भो उपजीव्य विरोधः, तर्हि वदति, भो यदि अजपदनिष्ठ शक्ति ज्ञानं भवति, शक्ति ज्ञानानन्तरं किं जातम्, आद् गुण इत्यस्य वाक्यार्थबोधः संजातः वर्तते। किं जातम्, अचपदनिष्ठ शक्ति ज्ञानानन्तरं किं जातम्, आद् गुण इत्यस्य वाक्यार्थबोधः संजातः। अतः अचपदनिष्ठ शक्ति ज्ञानं पुनः आद् गुण इत्यनेन अचपदनिष्ठा या शक्ति वर्तते, अकारादि चांद समुदाय घटकार्थ निरूपिता या शक्ति वर्तते, सा शक्ति यदि आद् गुणः अस्य सूत्रस्य अत्र प्रवृत्तिः भवति तथापि तस्याः शक्तेः विघातः न भविष्यति। यतो हि अकारादि चांद समुदाय घटक वर्णाः तु भविष्यन्तेव। नहीं समझे, यदि क्या करेंगे, आ से और चा तक अच पद की शक्ति क्या है, अकार आदि चांद समुदाय घटकार्थ निरूपिता शक्ति ही अच पद में है। अब वो यदि आद गुणा लग जाए, आ की स्थान में क्या हो जाए, ए हो जाए, इस तरह आयादि हो जाए, तब भी
क्या होगा, अकार आदि चांद समुदाय घटकार्थ निरूपिता शक्ति तो उसमें रहेगी ही, शक्ति का विघात होने वाला नहीं है। उपजीव्य विरोध तब होता जब आद गुण अजपद की शक्ति किसमें होती, अविकृत अकारादि चांद समुदाय घटकार्थ निरूपिता शक्ति अजपद में होती। अजपद में शक्ति क्या होती, अविकृत अकारादि चांत समुदाय घटकार्थ निरूपिता यदि शक्ति होती, या घटकार्थ में यदि शक्ति होती तो क्या होता, अकार आद गुणा के लगने के बाद अविकृत अकारादि चांद समुदाय घटकार्थ नहीं मिलता, विकृत मिलता, इसलिए क्या हो जाता, उपजीव्य विरोध हो जाता। तब उपजीव्य विरोधा संधि ना, ऐसा कहना ठीक था, लेकिन ऐसी बात तो है नहीं। क्यों, क्योंकि आद गुणा चाहे लगे, आद गुणा नहीं लगता था तब भी अचपद में कैसी शक्ति थी, आकार आदि चांद समुदाय घटकार्थ निरूपिता शक्ति थी। और आद गुणा यदि लग जाए तब भी किसमें शक्ति रहेगी, आकार आदि चांद समुदाय घटकार्थ निरूपिता शक्ति तो रहेगी ही। अतः शक्ति का विघात होने वाला नहीं है। अतः किम न भवति, अत्र उपजीव्य विरोधा नास्ति, उपजीव्य विरोधात् संधि न भवति इति वक्तुं न शक्यते। तस्मात् संधि भविष्यते व तस्याः संधेः वारणं कथं क्रियते, संहितायाः विवक्षणात् अपि च सौत्रत्वाद् अथवा संहितायाः अनुकरणत्वेन इति तु स्वादुत्पत्तेः अपि वारणं करणीयम्। तर्हि अत्र किं जातम्, अभी संहितायाः विवक्षणादेव किं करणीयं, संधेः वारणं करणीयं, न तो उपजीव्य विरोधात् संधि न इति एवं न वक्तुं शक्यते। कश्चित् वदति भो संधि यदि भविष्यति तर्हि संदेहः भविष्यति, आ इ इत्यस्य स्थाने किं भविष्यति, संधि भविष्यति चेत् ए भविष्यति, एवमेव अयादि आदेशः भविष्यति चेत् संदेहः भविष्यति। संधि होगी, एक के स्थान में अय आदेश हो जाएगा तो फिर क्या होने लगेगा, संदेह हो जाएगा कि यहाँ क्या था, ए है कि आई था, अय था, क्या है ये। तो भैया कहा संदेह से निवृत्ति तो व्याख्यानेन करणीया, व्याख्यानतः विशेष प्रतिपत्तिर नहीं संदेहात् अलक्षणम, लक्षणम अलक्षणम न भवति, शास्त्रम अननुष्ठापकं न भवति। संदेहा, संदेह से लक्षण क्या नहीं हो जाता, अलक्षण नहीं हो जाता, अननुष्ठापक नहीं हो जाता है, अपितु उस संदेह की निवृत्ति व्याख्यानतः व्याख्यानेन करणीय। तरही व्याख्यान से क्या हो जाएगा, हमको संदेह की निवृत्ति हो जाएगी। अतः यदि आद गुणा लग भी जाता है तो उपजीव्य विरोध नहीं है, अतः उपजीव्य विरोधात् संधिर्ना, ऐसा कहना ठीक नहीं है। व्याख्यान तो विशेष प्रतिपत्तिर नहीं संदेहात् अलक्षणम, ये यहीं से ज्ञापित है। लण अयुण सूत्रयो लकारद्वस्य उपादानेन अणीण ग्रहणेषु संदेहात् अनिर्णयो अतः व्याख्यान तो विशेष प्रतिपत्तिर नहीं संदेहात् अलक्षणम। लण अयुण सूत्रयो लकारद्वस्य उपादानेन अणीण ग्रहणेषु संदेहात् अनिर्णयो अतः व्याख्यान तो विशेष प्रतिपत्तिर नहीं संदेहात् अलक्षणम। यद्यपि यत्र बहु व्याख्यानम वर्तते तथापि बहु न वदामि चेत किम। देखिए अण और लण, इस सूत्र में क्या है, दो ठो ड़कार दो है, जिससे क्या हो गया, अण प्रत्याहार कहाँ से लिया जाए, जहां भी अण प्रत्याहार उच्चरित होगा, जैसे ढलोपे पूर्वस्य दीर्घोण, लोपे पूर्वो दीर्घस्य अणः इत्यत्र किमस्ति, अणः वर्तते, अणपदम् आगतम्। एवमेव यत्र कुत्रापि अणपदम् आगच्छति तत्र जिज्ञासा भवति, अत्र अणपदम् किमस्ति, अकारादिणान्त समुदाय घटक त्रित्व जात्यवच्छिन्न, त्रित्व जात्यवच्छिन्न बोध तात्पर्येण उच्चरितम् अणपदम्, अथवा अयुण अकारादिणान्त समुदाय घटक चतुर्दश वृत्ति वर्णत्व व्याप्य जात्यवच्छिन्न बोध तात्पर्येण उच्चरितम् अणपदम् इति संदेहः भवति। अर्थात अणपद क्या है, अकारादिणान्त समुदाय घटक, अर्थात यहाँ तीन वर्णों का अण यदि अयुण के ऋण तक लेते हो तो कितने वर्ण का बोध होगा, तीन वर्ण का। और यदि क्या करते हो, आ से लेकर के लण के ऋण तक लेते हो तो 14 वर्णों का बोध होता है। तो इस तरह से यदि अण अयुण के ऋण तक लेते हो तो 3 वर्णों का बोध होगा। तो संदेह, जहां भी अण प्रत्याहार आएगा तो वहां क्या संदेह होगा कि यहाँ अणपद क्या है,
3 वर्णों का बोध कराने के लिए उच्चरित है कि 14 वर्णों का बोध कराने के लिए उच्चरित है, ऐसा संदेह होगा। इस संदेह की निवृत्ति करने के लिए, संदेह की निवृत्ति कैसे होगी? तो व्याख्यानता हो। व्याख्यानता क्या है? तो कहा कि इसी तरह ईण में भी संदेह होगा कि ईण कहां तक है, पूर्व तक लें कि पर तक लें। तो कहा भैया ऋते अनुदित पूर्वेण परेण ग्रहा किमस्ति परेण ग्रहा सर्वे पूर्वेण ग्रहामता ऋते अनुदित सवर्णस्य इत्येदेकं परेण तु। अर्थात किमस्ति अण प्रत्याहारः किं गृह्यते? पूर्वेण ळकारेण गृह्यते ऋते अणुदित सवर्णस्य। अणुदित सवर्णं त्यक्त्वा अणुदित सवर्णस्य चा प्रत्ययः अस्मिन् सूत्रे एव केवलं किं गृह्यते? परळकारेण अण प्रत्याहारः गृह्यते। अन्यत्र सर्वत्रापि अण प्रत्याहारः पूर्वळकारेण गृह्यते। एवमेव इण प्रत्याहारोऽपि किं गृह्यते? परळकारेण गृह्यते, न तो पूर्वळकारेण। कथं ज्ञायते? किं प्रमाणमत्र कि इण प्रत्याहारः पूर्वळकारेण न गृह्यते अपितु इण प्रत्याहारः परळकारेण गृह्यते। अत्र किं प्रमाणम्? इण प्रत्याहार पूर्वळकार तक नहीं लिया जाता है अपितु परळकार तक लिया जाता है, इसमें क्या प्रमाण है? तो कहा अचिष्णु धातु ब्रुवाम योर युवं वंगौ अस्मिन् सूत्रे यवो इति वर्तते। किं वर्तते? यवो इति वर्तते। भगवता पाणिनिना यवो इति पठितं वर्तते। यवो ये पढ़ा गया, इसका क्या मतलब है? अगर क्या होता, यवो से क्या लिए गए हैं वहां? ई उ। यवो से क्या लिए गए हैं? ई उ। अब यदि बताइए, यदि ये वो इण प्रत्याहार यदि पूर्वकार तक भी लिया जाता, इण प्रत्याहार यदि पूर्वकार तक भी लिया जाता तो क्या कहते वहां? इण पूर्वकार तक लिया जाता तो इण प्रत्याहार में कितने वर्ण आते? ई उ। कितने वर्ण आते? ई उ इण प्रत्याहार में आ जाते, 2 ही वर्ण ना आते। वहां यवोह में कितने वर्ण लिए गए हैं? 2 वर्ण ई उ। तो वहां यवोह की जगह क्या पढ़ते भगवान पाणिनि? इणः पढ़ देते। किंतु किं पठितं वर्तते? यवो इति पठितं वर्तते। यतो हि किंतु यदि इण प्रत्याहारः पूर्वकारेण अपि स्यात्, यदि इण प्रत्याहार पूर्वकार तक भी होता, पूर्वकार से भी होता, तो क्या कहना चाहिए था? इणः कहना चाहिए था। क्यों कहना चाहिए इणः? क्योंकि लाघव है। यवोह की अपेक्षा इणः कहने में क्या है? लाघव। इणः कहते हो तो कितनी मात्रा होती है? ई की 1 मात्रा और ळ की आधी मात्रा, विसर्ग की आधी मात्रा, 2 मात्रा होती है इणः। और यदि ये वो कहते हो तो गिन लो कितनी मात्रा होती है? या व और ओ की 2 मात्रा, ओ की 2 मात्रा और इधर आधी मात्रा य की, आधी मात्रा वा की, आधी विसर्ग की, तो 2.5 हो जा रही है। अतः क्या है? मात्राकृत लाघव है और मात्राकृत महान लाघव होने के कारण क्या कहना चाहिए? भगवान पाणिनि जी को इणः कहना चाहिए, इणः इस पद के द्वारा निर्देश कहना चाहिए, लेकिन भगवान पाणिनि जी ने ऐसा नहीं किया है। उन्होंने यवो इति गुरु निर्देश किया, जिससे पता चलता है कि क्या नहीं होता? इण प्रत्याहार पूर्णकार तक नहीं होता है। और यदि इण कहते तो बहुत सारे वर्ण आने लगते, हमको लेना क्या है? केवल इष्ट वहां ई उ का ही बोध इष्ट है। अतः इसीलिए क्या किया भगवान पाणिनि जी ने? यवो इति निर्देशः कृतः भगवता पाणिनिना। तस्मात् ज्ञायते यद इण प्रत्याहारः किं गृह्यते? पूर्वकारेणैव न गृह्यते अपितु परलकारेण गृह्यते। एवमेव अण प्रत्याहारः किं गृह्यते? इण प्रत्याहारः परलकारेण गृह्यते, पूर्वकारेण न गृह्यते।
एवमेव अण प्रत्याहारः सर्वत्रैव पूर्वकारेण गृह्यते अणुदिस् वर्णस्य इत्यत्र पूर्वकारेण गृह्यते इति व्याख्यानेन ज्ञातव्यम्। अणुदिस् वर्णस्य में उर्रित इत्यादि में तपर करणात् हम जानते हैं कि क्या नहीं होता, अणुदिस् वर्णस्य प्रत्याहारस्मिन् सूत्र में अण प्रत्याहार क्या लिया गया, परलकार तक लिया गया। तो आगे आएगा और भी बताया जाएगा, अभी इतना ही उसके विषय में बताते हैं कि उरित अणुदिस् वर्णस्य प्रत्याहारस्मिन् सूत्रे अण पदेन परलकारेण अण प्रत्याहारः गृह्यते अपि च सर्वत्रैव अन्यत्र किं गृह्यते, पूर्वकारेण अण प्रत्याहारः गृह्यते। एवमेव इण प्रत्याहारः केवलं इण प्रत्याहारः सर्वत्रैव किं गृह्यते, परलकारेण गृह्यते, न तु पूर्वकारेण। यवोः इति गुरुनिर्देशात् तस्मात् इदं सिद्धं जातं यत् किमस्ति उपजीव्य विरोधः नास्ति, अतः उपजीव्य विरोधात् संधिर्न इति यदि ये वदन्ति तत् समीचीनं नास्ति। एवमेव च यदि किं क्रियते, यदि अपि च संधि कथं न भवति अस्मिन् विषये इतोपि पक्षाः सन्ति। तत्र केचन वदन्ति एते आयु इत्यादयः स्वरादयः सन्ति, स्वराः सन्ति, आयु इत्यादयः स्वराः सन्ति। स्वराः सन्ति चेत् उपसर्ग विभक्ति स्वर प्रतिरूपकाश्च इति निपातगण यत् निपातगणं वर्तते तदन्तर्गणसूत्रेण किं भवति, एतेषां निपातसंज्ञा भवति। अतः निपातत्वेन किं भवति, निपाते कादनाङ्ग इत्यनेन प्रकृतिसंज्ञा भवति, अप्लुत प्रगृह्या च नित्यम् इत्यनेन प्रकृतिभावः भवति। अप्रकृतिभावात् किं न भवति, संधि न भवति। प्रकृत्या स्वरूपेण अवतिष्ठन्ति केवलं, तत्र संधिः न भवति इत्यपि केचन वदन्ति। अतः संधिर्न स्वादुत्पत्तिः न अनुकरणेन सौत्रत्वाच्च वर्णभ्यो न विभक्ति उत्पत्ति। यदा विभक्ति उत्पत्तिः न भवति अतएव समासोऽपि न भवति। सुबन्तत्वाविरः एवमेव च अत्र विचारः सञ्जातः। अत्र केचन वदन्ति अत्र कारप्रत्ययः कथं न भवति। आयु इत्यादि यथा अकारः इकारः ककारः खकारः इत्यादि सर्वत्रैव दृश्यते, तर्हि वर्णात्कारः अनेन वार्तिकेन यथा अकारः इकारः उकारः इत्यादि स्थलेषु आ का ख इत्यादि वर्णात् किं भवति, कारप्रत्ययः भवति। तद्वदेव अत्र कारप्रत्ययः कथं न भवति चेत् वदामि नास्ति भो, अत्र कारप्रत्ययः न भवति। केन, वर्णात्कारः इत्यनेन। यतोहि तस्य अर्थः वर्णात्कार प्रत्ययः भवति, तर्हि अत्र वर्ण तु वर्तते एव, आवर्ण वर्तते, ई वर्ण वर्तते, तस्मात् कार प्रत्ययः भवति। तर्हि वर्णात्कार प्रत्ययः अनेन वार्तिकेन अत्र कार प्रत्ययः कथं न भवति। तर्हि अस्य समाधानं ज्ञातव्यम्। अत्र वर्णात्कारः अनेन किं न भवति, कार प्रत्ययः न भवति। कथं, रोगाख्यायां ळमुल बहुलं, रोगाख्यायां ळमुल बहुलम् अनेन किं भवति, बहुल इति पदस्य अत्र अनुवृत्तिः आगच्छति। बहुल इति पदम् अनुवर्तते, तेन किं भवति, बाहुल्कात् कार प्रत्ययः न भवति। बाहुल्कात् इत्यस्य किं तात्पर्यम्, तो बाहुल्कीय द्वितीय लक्षण क्वचित् अप्रवृत्ति पद बोध्यत्वात्। बाहुल्कात् कार प्रत्ययः न भवति इत्यस्य तात्पर्यं बाहुल्कीय द्वितीय लक्षण क्वचित् अप्रवृत्ति पद बोध्यत्वात् कार प्रत्ययः न भवति। देखो बाहुल माने क्या होता है, तो शास्त्रों में लिखा है क्वचित् प्रवृत्तिः क्वचित् अप्रवृत्तिः क्वचित् विभाषा क्वचिदन्यदेव विधिर्विधानं बहुधा समीक्षं चतुर्विधं बाहुल्कं वदन्ति इति रीत्या किमस्ति, क्वचित् प्रवृत्तिः भवति क्वचित् अप्रवृत्तिः भवति। अतः अत्र किमस्ति, वर्णात्कारः इत्यस्य क्वचित् प्रवृत्तिः भविष्यति क्वचित् अप्रवृत्तिः भविष्यति। अत्र किं जातं वर्तते, अप्रवृत्तिः संजातं वर्तते, क्वचित् प्रवृत्तिः क्वचित् अप्रवृत्तिः। तो अत्र किं जातं वर्तते, क्वचित् अप्रवृत्तिः वर्तते।
अप्रवृत्ति संजाता वर्तते, अतः अत्र कारप्रत्ययः न भवति। अतः बाहुल्यकीय द्वितीय लक्षणं किं वर्तते? प्रथम लक्षणम् अस्ति क्वचित् प्रवृत्तिः इति वर्तते, द्वितीय लक्षणं किम् अस्ति? क्वचित् अप्रवृत्तिः इति वर्तते। अतः बाहुल्यकीयं यद् द्वितीय लक्षणं वर्तते क्वचित् अप्रवृत्तिः इति, तत् किमस्ति? क्वचित् तत् बोध्यं वर्तते। अतः बाहुल्यकीय द्वितीय लक्षण क्वचित् अप्रवृत्ति पद बोध्यत्वात् किं न भवति? अयुण् इत्यादिषु कारप्रत्ययः न भवति। अतः संपूर्णमस्य तात्पर्यं ज्ञातव्यं यत् अयुण् इत्यादयः वर्णाः कारप्रत्ययनिष्ठ विधेयता निरूपित उद्देश्यत्वाभाववन्तः। कारप्रत्ययनिष्ठ विधेयता निरूपित उद्देश्यत्वाभाववन्तः। बाहुल्यकीय द्वितीय लक्षण क्वचिद अप्रवृत्ति पद बोध्यत्वात्। अयुण इत्यादि जो वर्ण है वो क्या है? कार प्रत्यय के उद्देश्य ही नहीं है। अयुण इत्यादि वर्ण क्या नहीं है? कार प्रत्यय के उद्देश्य ही नहीं है। क्यों? बाहुल्यकीय द्वितीय लक्षण जो क्वचिद अप्रवृत्ति पद है उससे बोध्य होने के कारण, बाहुल्यकीय जो द्वितीय लक्षण है क्वचिद अप्रवृत्ति तद बोध्य होने के कारण अयुण इत्यादि में क्या नहीं होता? अयुण इत्यादि क्या नहीं है? कार प्रत्यय के उद्देश्य ही नहीं है। कार प्रत्ययनिष्ठ उद्देश्यता निरूपित विधि, कार प्रत्ययनिष्ठ विधेयता निरूपित उद्देश्यत्वाभावान है। तो अयुण इत्यादयः वर्णाः कार प्रत्ययनिष्ठ विधेयता निरूपित उद्देश्यत्वाभावन्तः बाहुल्यकीय द्वितीय लक्षण क्वचिद अप्रवृत्ति पद बोध्यत्वात्। तस्मात् किं न भवति? अयुण इत्यादि वर्णेषु कार प्रत्ययः न भवति। बाहुल्यकात् इति समाधानं वर्तते। अत्र वर्णात्कारः अस्य वार्तिकस्य चर्चा संजाता वर्तते। वर्णात्कारः इस वार्तिक का चर्चा ही हुआ तो तदर्थस्य उपरि विचारः किंचित् क्रियते। तर्हि वर्णात्कारः अस्य अर्थः कः? यदि वर्णात्कारः अस्य अर्थः स्वीक्रियते, वर्णात् कार प्रत्ययः भवति। अस्त्येव वर्णात्कारः इत्युक्ते वर्णात् कार प्रत्ययः भवति। यथा आ किम् अस्ति? वर्ण अस्ति, अतः वर्णात् कार प्रत्ययः भवति। इ वर्ण अस्ति, तस्मात् कार प्रत्ययः भवति। तर्हि उच्यते घट पट इत्यादि शब्दाः सन्ति। घट पट इत्यादि शब्दाः सन्ति। तर्हि घट इत्यत्र घ अस्ति, आ अस्ति, ट अस्ति, आ अस्ति, चत्वारः वर्णाः सन्ति। घकारः, अकारः, टकारः, अकारः। घकारोत्तरवर्ती अकार, टकारोत्तरवर्ती अत्। अतः अत्र किमस्ति? घट इत्यत्र अकारः वर्तते। घटकतया प्रविष्ट अकारः अस्ति नास्ति वा? घकारः अस्ति नास्ति वा? टकारः अस्ति नास्ति वा? अकारः अस्ति नास्ति वा? इति वर्णाः सन्ति। तस्मात् एतेभ्यः अपि घट पट इत्यादि शब्द घटकीभूताः ये वर्णाः सन्ति, तेभ्यः अपि कारप्रत्ययापत्तिः चेत् बहु अनिष्टं रूपं भविष्यति। घ भविष्यति घकार, अकार, टकार, अकार इत्यादि किम् अनिष्टं रूपं भविष्यति। अतः वर्णात्कारः इत्यस्य किं तात्पर्यम्? वर्णात्कार प्रत्ययः भवति इत्यर्थः यदि स्वीक्रियते तर्हि घट इत्यत्र किमस्ति? घकारोऽपि वर्णः वर्तते, अकारोऽपि वर्णः वर्तते, टकारोऽपि वर्णः वर्तते, अकारोऽपि वर्णः वर्तते। अतः एतेभ्यः प्रत्येक वर्णेभ्यः किं भविष्यति? कार प्रत्ययः भविष्यति। चेत् घकार, अकार, टकार, अकार इति किम् अनिष्टं, बहु अनिष्टं भविष्यति। तस्मात् वर्णात्कारः इत्यस्य कः अर्थः? तर्हि उच्यते वर्णबोधकात् कार प्रत्ययः। कः अर्थः? वर्णबोधकात् कार प्रत्ययः। तर्हि किमस्ति? घट इत्यत्र घकारः यः वर्तते, अकारः यः वर्तते, टकारः यः वर्तते, अकारः यः वर्तते, स किं नास्ति? वर्णबोधकः नास्ति। कस्य बोधकः वर्तते? घटत्वविशिष्ट घटार्थबोधकः बोधकाः इति वर्तन्ते। न तु किमस्ति? घकारस्य वर्णस्य बोधकाः सन्ति। अतः किं न भवति? एतेभ्यः घट पट इत्यादि शब्द घटकीभूतेभ्यः
घकारादि वर्णेभ्यः कारप्रत्ययस्य आपत्तिः नास्ति। तस्मात् वर्णात् कारः इत्यस्य अर्थः संजातः वर्तते वर्णबोधकात् कारप्रत्ययः। वर्णबोधकात् कारप्रत्ययः भवति। किन्तु यदि वर्णात् कारः अस्य अर्थः यदि एवं स्वीक्रियते वर्णबोधकात् कारप्रत्ययः, तर्हि गीप् टाप् इत्यादि शब्देभ्यः अपि किं भविष्यति? कारप्रत्ययापत्तिः। यतोहि गीप् किम् अस्ति? इकारस्य बोधकः वर्तते। टाप् किम् अस्ति? अकारस्य बोधकः वर्तते। अतः वर्णबोधकाः सन्ति न वा? एते वर्णबोधकाः सन्ति न वा? वर्णबोधकाः सन्ति। अकार रूप वर्णस्य बोधकः टाप् वर्तते, ऐकार रूप वर्णस्य बोधकः गीप् वर्तते। तस्मात् किं भविष्यति? एतेभ्यः अपि कारप्रत्ययः भविष्यति चेत् गीप्कारः टापकारः इत्यादि प्रयोगाः भविष्यन्ति चेत् अनिष्टं भविष्यति। अतएव तथा च अतः वर्णात्कारः इत्यस्य अर्थः वर्णबोधकात् कारप्रत्ययः इत्यर्थः अपि नैव स्वीकर्तुं शक्यते। तस्मात् वर्णात्कारः इत्यस्य अर्थः अग्रे श्वः विचारः इत्यस्य उपरि भविष्यति। अद्य एतावदेव उक्त्वा अहं विरमामि। श्वः पुनर्मिलामि। भवन्तां समेषां स्वागतं व्याहरामि। अस्तु, नमो नमः। सर्वेभ्यो हरि ओम्।